श्रीकनकधारास्तोत्रम्। अङ्गं हरिपुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया। मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशूरमधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशान्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराया। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनेनिकपक्ष्मनेत्रं भूते भवेन्मम भुजङ्गशयाङ्गनाया। बाह्वान्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया। कालाम्बुदा ललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव। मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाया। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाज मधुमाथिनि मन्मथेन। मय्यापतितदेहमन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकाया। दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे। दुष्कर्मघर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाह। इष्टाविशिष्टमतयोपयया दयाद्र दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते। दृष्टिः प्रहिष्टिकमलोदरदीप्तिरिष्टां पुष्टिं कृपिष्टि मम पुष्करवेष्टिराया। गिरदेवतेति गरुडध्वजसुन्दरेति साकम्भरेति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्नै नमोऽस्तु रमणीयगुणार्णवायै। शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालेकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि। तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्निशं कलयन्तु मान्ये। यटकटाक्षमुपासनविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसे त्वां मुरारे हृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांसुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। दिग्धस्तिभिः कनककुम्भमुखावसृष्टा। स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननी ममेशा लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरिपाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृतिमं दयाया। स्तुवन्ति ये स्तुतभिरमेभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरतरभाग्यभागिनो भवन्ति ते भुवबुद्धभाविताशयाः। अङ्गं हरिपुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया। मुग्धा मुहुर्विदधते वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशूरमधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशान्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराया। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रं भूते भवेन्मम भुजङ्गशयाङ्गनाया। बाह्वान्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया। कालाम्बुदा ललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाया। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाज मधुमाथिनि मन्मथेन मय्यापतितदिहमन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकाया। दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः। इष्टाविशिष्टमतयोपयया दयाद्र दृष्टा त्रिविष्टपदं सुलभं लभन्ते दृष्टिः प्रहिष्टिकमलोदरदीप्तिरिष्टां पुष्टिं कृपिष्टि मम पुष्करवेष्टिराया। गिरदेवतेति गरुडध्वजसुन्दरेति साकम्भरेति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्नै नमोऽस्तु रमणीयगुणार्णवायै। शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालेकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि तद्वन्दनानि दुरिताहरणोद्यतानि। मामेव मातर्निशां कलयन्तु मान्ये। यट्कटाक्षमुपासनविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसे त्वां मुरारे हृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांसुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननी ममेशा लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरिपाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृतिमं दयाया। स्तुवन्ति ये स्तुतभिरमेभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरतरभाग्यभागिनो भवन्ति ते भुवबुद्धभाविताशयाः। अङ्गं हरे पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया। मुग्धा मुहुर्विदधते वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशूरमधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाय। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशान्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराय। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनेनिकपक्ष्मनेत्रं भूते भवेन्मम भुजङ्गशयाङ्गनाय। बाह्वान्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाय। कालाम्बुदा ललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव। मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाय। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाज मधुमाथिनि मन्मथेन। मय्यापतितदिहमन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकाया। दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गसि सौविषण्णे। दुष्कर्मघर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाह। इष्टाविशिष्टमतयोपयया दयाद्र दृष्टा त्रिविष्टपदं सुलभं लभन्ते। दृष्टिः प्रहिष्टिकमलोदरदीप्तिरिष्टां पुष्टिं कृपिष्टि मम पुष्करविष्टिराय। गिरदेवतेति गरुडध्वजसुन्दरेति साकम्भरेति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्नै नमोऽस्तु रमणीयगुणार्णवायै। शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालेकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्निशां कलयन्तु मान्ये। यटकटाक्षमुपासनविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसे त्वां मुरारे हृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांसुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यं। दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजलप्तुताङ्गीं प्रातर्नमामि जगतां जननी ममेशा लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरिपाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृतिमं दयाया। स्तुवन्ति ये स्तुतभिरमेभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरतरभाग्यभागिनो भवन्ति ते भुवबुद्धभाविताशयाः। अङ्गं हरे पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया। मुग्धा मुहुर्विदधते वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशूरमधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशान्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराया। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनेनिकपक्ष्मनेत्रं भूते भवेन्मम भुजङ्गशयाङ्गनाया। बाह्वान्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया। कालाम्बुदा ललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव। मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाया। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाज मधुमाथिनि मन्मथेन। मय्यापतितदेहमन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकाया। दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे। दुष्कर्मघर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः। इष्टाविशिष्टमतयोपयया दयाद्र दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते। दृष्टिः प्रहिष्टिकमलोदरदीप्तिरिष्टां पुष्टिं कृपिष्टि मम पुष्करविष्टिराय। गिरदेवतेति गरुडध्वजसुन्दरेति शाकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्नै नमोऽस्तु रमणीयगुणार्णवायै। शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालेकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्निशां कलयन्तु मान्ये। यटकटाक्षमुपासनविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसे त्वां मुरारे हृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांसुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यं। दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननी ममेशा लोकाधिनाथगृहिणीममृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरिपाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृतिमं दयाया। स्तुवन्ति ये स्तुतभिरमेभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरतरभाग्यभागिनो भवन्ति ते भुवबुद्धभाविताशयाः। अङ्गं हरिपुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया। मुग्धा मुहुर्विदधते वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशूरमधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशान्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराया। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनेनिकपक्ष्मनेत्रं भूते भवेन्मम भुजङ्गशयाङ्गनाया। बाह्वान्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया। कालाम्बुदा ललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव। मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाया। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाज मधुमाथिनि मन्मथेन। मय्यापतितदिह मन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकाया दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरं नारायण प्रणयिनी नयनाम्बुवाह इष्टाविशिष्टमतयोपयया दयाद्र दृष्टा त्रिविष्टपदं सुलभं लभन्ते दृष्टिः प्रहिष्टिकमलोदरदीप्तिरिष्टां पुष्टिं कृपिष्टि मम पुष्करविष्टिराय गिरदेवतेति गरुडध्वजसुन्दरेति साकम्भरीति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्नै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालेकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्निशं कलयन्तु मान्ये। यटकटाक्षमुपासनविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसे त्वां मुरारे हृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांसुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननी ममेषा लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरिपाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृतिमं दयाया। स्तुवन्ति ये स्तुतभिरमेभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरतरभाग्यभागिनो भवन्ति ते भुवबुद्धभाविताशयाः। अङ्गं हरे पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया। मुग्धा मुहुर्विदधति वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशूरमधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशान्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराया। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनेनिकपक्ष्मनेत्रं भूते भवेन्मम भुजङ्गशयाङ्गनाया। बाह्वान्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया। कालाम्बुदा ललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव। मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाया। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाज मधुमाथिनि मन्मथेन। मय्यापतितदिहमन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकाया। दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गसि सौविषण्णे। दुष्कर्म घर्ममपनीय चिराय दूरं नारायण प्रणयिनी नयनाम्बुवाह। इष्टाविशिष्टमतयोपयया दयाद्र दृष्टा त्रिविष्टपदं सुलभं लभन्ते। दृष्टिः प्रहिष्टिकमलोदरदीप्तिरिष्टां पुष्टिं कृपिष्टि मम पुष्करवेष्टिराया। गिरदेवतेति गरुडध्वजसुन्दरेति साकम्भरेति शशिशेखरवल्लभेति। सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्ने नमोऽस्तु रमणीयगुणार्णवायै। शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालेकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै। नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि। तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्निशं कलयन्तु मान्ये। यटकटाक्षमुपासनविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसे। त्वां मुरारे हृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांसुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यं। दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननी ममेशा लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरिपाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृतिमं दयाया। स्तुवन्ति ये स्तुतभिरमेभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां। गुणाधिका गुरतरभाग्यभागिनो भवन्ति ते भुवबुद्धभाविताशयाः। अङ्गं हरे पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया। मुग्धा मुहुर्विदधते वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि। मालादृशूरमधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि। ईशान्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराय आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनेनिकपक्ष्मनेत्रं भूते भवेन्मम भुजङ्गशयाङ्गनाया बाह्वान्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया कालाम्बुदा ललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाज मधुमाथिनि मन्मथेन मय्यापतितदेहमन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकाया दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाह इष्टाविशिष्टमतयोपययादयाद्र दृष्टा त्रिविष्टपदं सुलभं लभन्ते दृष्टिः प्रहिष्टिकमलोदरदीप्तिरिष्टां पुष्टिं कृपिष्टि मम पुष्करवेष्टिराय गिरदेवतेति गरुडध्वजसुन्दरेति साकम्भरेति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्नै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालेकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्निशं कलयन्तु मान्ये। यटकटाक्षमुपासनविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसे त्वां मुरारे हृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांसुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यं। दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननी ममेशा लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरिपाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृतिमं दयाया। स्तुवन्ति ये स्तुतभिरमेभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरतरभाग्यभागिनो भवन्ति ते भुवबुद्धभाविताशयाः। अङ्गं हरे पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया। मुग्धा मुहुर्विदधते वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशूरमधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशान्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराया। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनेनिकपक्ष्मनेत्रं भूते भवेन्मम भुजङ्गशयाङ्गनाया। बाह्वान्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया। कालाम्बुदा ललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव। मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाया। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाज मधुमाथिनि मन्मथेन। मय्यापतितदेहमन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकाया। दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे। दुष्कर्मघर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाह। इष्टाविशिष्टमतयोपयया दयाद्र दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते। दृष्टिः प्रहिष्टिकमलोदरदीप्तिरिष्टां पुष्टिं कृपिष्टि मम पुष्करवेष्टिराया। गिरदेवतेति गरुडध्वजसुन्दरेति साकम्भरेति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्ने नमोऽस्तु रमणीयगुणार्णवायै। शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालेकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै। नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि। तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्निशं कलयन्तु मान्ये। यटकटाक्षमुपासनविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसे त्वां मुरारे हृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांसुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननी ममेशा लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरिपाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृतिमं दयाया। स्तुवन्ति ये स्तुतभिरमेभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरतरभाग्यभागिनो भवन्ति ते भुवबुद्धभाविताशयाः। अङ्गं हरे पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया। मुग्धा मुहुर्विदधते वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशूरमधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशान्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराया। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनेनिकपक्ष्मनेत्रं भूते भवेन्मम भुजङ्गशयाङ्गनाया। बाह्वान्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया। कालाम्बुदा ललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाया। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाज मधुमाथिनि मन्मथेन मय्यापतितदिहमन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकाया। दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म घर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः। इष्टाविशिष्टमतयोपयया दयाद्र दृष्टा त्रिविष्टपदं सुलभं लभन्ते दृष्टिः प्रहिष्टिकमलोदरदीप्तिरिष्टां पुष्टिं कृपिष्टि मम पुष्करवेष्टिराया। गिरदेवतेति गरुडध्वजसुन्दरेति साकम्भरेति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्नै नमोऽस्तु रमणीयगुणार्णवायै। शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालेकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्निशां कलयन्तु मान्ये। यटकटाक्षमुपासनविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसे त्वां मुरारे हृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांसुकगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननी ममेशा लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरिपाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृतिमं दयाया। स्तुवन्ति ये स्तुतभिरमेभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरतरभाग्यभागिनो भवन्ति ते भुवबुद्धभाविताशयाः। अङ्गं हरिपुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया। मुग्धा मुहुर्विदधते वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि मालादृशूरमधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाय। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशान्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराय। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम् आकेकरस्थितकनीनिकपक्ष्मनेत्रं भूते भवेन्मम भुजङ्गशयाङ्गनाय। बाह्वान्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाय। कालाम्बुदा ललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव। मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाय। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाज मधुमाथिनि मन्मथेन। मय्यापतितदिहमन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकाया। दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गशिशौ विषण्णे। दुष्कर्म घर्ममपनीय चिराय दूरं नारायण प्रणयिनी नयनाम्बुवाः। इष्टाविशिष्टमतयोपयया दयाद्र दृष्ट्या त्रिविष्टपदं सुलभं लभन्ते। दृष्टिः प्रहिष्टिकमलोदरदीप्तिरिष्टां पुष्टिं कृपिष्टि मम पुष्करविष्टिराय। गिरदेवतेति गरुडध्वजसुन्दरेति साकम्भरेति शशिशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै। श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्ने नमोऽस्तु रमणीयगुणार्णवायै। शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्टै नमोऽस्तु पुरुषोत्तमवल्लभायै। नमोऽस्तु नालेकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै। नमोऽस्तु सोमामृतसोदरायै। नमोऽस्तु नारायणवल्लभायै। सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि। तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्निशां कलयन्तु मान्ये। यटकटाक्षमुपासनविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसे त्वां मुरारे हृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांसुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजलप्तुताङ्गीं प्रातर्नमामि जगतां जननी ममेशा लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं। कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरिपाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृतिमं दयाया। स्तुवन्ति ये स्तुतभिरमेभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरतरभाग्यभागिनो भवन्ति ते भुवबुद्धभाविताशयाः। अङ्गं हरे पुलकभूषणमाश्रयन्ति भृङ्गाङ्गनेव मुकुलाभरणं तमालम्। अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवताया। मुग्धा मुहुर्विदधते वदने मुरारे प्रेमत्रपा प्रणिहितानि गतागतानि। मालादृशूरमधुकरीव महोत्पलेया सा मे श्रियं दिशतु सागरसम्भवाया। विश्वामरेन्द्रपदविभ्रमदानदक्षम् आनन्दहेतुरधिकं मुरविद्विषोऽपि ईशान्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिराया। आमीलिताक्षमधिगम्य मुदा मुकुन्दम् आनन्दकन्दमनिमेषमनङ्गतन्त्रम्। आकेकरस्थितकनेनिकपक्ष्मनेत्रं भूते भवेन्मम भुजङ्गशयाङ्गनाया। बाह्वान्तरे मधुजितः श्रितकौस्तुभेया हारावलीव हरनीलमयी विभाति। कामप्रदा भगवतोऽपि कटाक्षमाला कल्याणमावहतु मे कमलालयाया। कालाम्बुदा ललितो रसिकैटभारे धाराधरे स्फुरति या तडिदङ्गनेव। मातुः समस्तजगतां महनीयमूर्तिः भद्राणि मे दिशतु भार्गवनन्दनाया। प्राप्तं पदं प्रथमतः खलु यत्प्रभावात् माङ्गल्यभाज मधुमाथिनि मन्मथेन। मय्यापतितदेहमन्थरमीक्षणार्धं मन्दालसं च मकरालयकन्यकाया। दद्यादयानुपवनो द्रविणाम्बुधाराम् अस्मिन्न किञ्चन विहङ्गसि सौविषण्णे। दुष्कर्मघर्ममपनीय चिराय दूरं नारायणप्रणयिनी नयनाम्बुवाः। इष्टाविशिष्टमतयोपयया दयाद्र दृष्टा त्रिविष्टपदं सुलभं लभन्ते। दृष्टिः प्रहिष्टिकमलोदरदीप्तिरिष्टां पुष्टिं कृपिष्टि मम पुष्करविष्टिराया। गिरदेवतेति गरुडध्वजसुन्दरेति साकम्भरेति शशिशेखरवल्लभेति। सृष्टिस्थितिप्रलयकीलिषु संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रुत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्नै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु शतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालेकनिभाननायै नमोऽस्तु दुग्धोदधिजन्मभूम्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदानि विभवानि सरोरुहाक्षि तद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातर्निशां कलयन्तु मान्ये। यटकटाक्षमुपासनविधिः सेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसे त्वां मुरारे हृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांसुखगन्धमाल्यशोभे भगवती हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरे प्रसीद मह्यम्। दिग्धस्तिभिः कनककुम्भमुखावसृष्टा स्वरवाहिनी विमलचारुजलप्लुताङ्गीं प्रातर्नमामि जगतां जननी ममेशा लोकाधिनाथगृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूरतरङ्गितैरिपाङ्गै अवलोकय मां किञ्चनानां प्रथमं पात्रं कृतिमं दयाया। स्तुवन्ति ये स्तुतभिरमेभिरन्वहं त्रयीमयीं त्रिभुवनमातरं रमां गुणाधिका गुरतरभाग्यभागिनो भवन्ति ते भुवबुद्धभाविताशयाः।